हरि ओम श्री गणेशाय नमः। हम गजाननं भूतगणादिसेवितं कपितजम्बुफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं। श्री गजानन भगवान की जय। ओम विष्णुर्विष्णुर्विष्णोः अद्य पूर्वो शुभयोगे शुभनक्षत्रे यथायथम राशिस्थानस्थितेषु सत्सु एवं ग्रहगुणविशेषणविशिष्टायां शुभपुण्यसुतोः अमुकपुत्रस्य अमुकनाम्नः यजमानस्याः मार्कण्डेयवाच सावर्णे सूर्यतनयो यो मनो कथतेष्टमः इत्याद्यारभ्य सावर्णेर्भविता मनोः इत्यन्तं दुर्गा सप्तशती पाठमहं करिष्ये। अथ देव्या कवचम् ओमस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दाः चामुण्डा देवता कन्या सोक्तमातरो बीजम् दिग्बन्ध देवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठङ्गत्वेन जपे विनियोगाः। ओम नमः चण्डिकायै। ओम मार्कण्डेय उवाच ओम यद्गुह्यं परमं लोके सर्वरक्षां करं नृणां यन्यकस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्तु गुह्यतमं विप्रसर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति च अष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता। उत्कान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ता शरणं गताः न तेषां जायते किञ्चित् शुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखं भयन्नहि येस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशे रक्षसे तन्न संशयाः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना इन्द्रिगजसमारूढा वैष्णवी गरुडा समा माहेश्वरी वृषारूढ़ा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरणभूषिता इत्येता मातरा सर्वा सर्वयोगसमन्विताः नानाभरण शोभाढ्या नानारत्नपशोभिता दर्शन्त्रथमारूढ़ा दैव्यक्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशुमेव च कुन्तायुधं त्रिशूलं च शार्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधा नित्यं देवानां च हिताय वै। नमस्तेस्तु महारुद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशने त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिने प्राच्यां रक्षन्तु मामेन्द्रिय अग्नेयाम् अग्निदेवता दक्षिणे वतु वाराहि नैऋत्यां खड्गधारिणे प्रतिष्ठां वारुणे रक्षत वायव्यां मृगवाहिनी उदिश्यां पातु कौमारी ईशान्यां शूलधारिणे ऊर्ध्वं ब्रह्माणि मे रक्षत ददस्तात् वैष्णवी तथा एवं दशो दिशो रक्षे चामुण्डा शववाहना जया मे चाग्रता पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे च पराजिता शिखा मद्योतिने रक्षेत धूमामूर्धनि व्यवस्थिता मालाधारी ललाटे च भ्रुव रक्षेत यशस्विनी त्रिनेत्रा च भ्रुवर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलोकालिका रक्षेत कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका धरी चामृतकला जिह्वायां च सरस्वती नन्तन रक्षतु कौमारी कंठदेशे तु चण्डिका घंटिकां चित्रघंटा च महामाया च तालुके कामाक्षी चिम्बुकं रक्षत वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरे नीलग्रीवा वैकण्ठे नलिकां नलकुबरी स्कन्दयो खड्गिनी रक्षत बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षत अम्बिकां चाङ्गुलेषु च नखाञ्चुलेश्वरी रक्षत कुक्षो रक्षत कुलेश्वरी कुलेश्वरी स्तनो रक्षण महादेवी मनाशोक विनाशिनी हृदय ललिता देवी उदरे शूलधारिणी नाभोज कामिनी रक्षत गुह्यं गुह्येश्वरी तथा पूतना कामि कामेढ्रं गुदे महिषवाहिनी कट्यां भगवती रक्षत जानुनि विन्दवासिनी जंगे महाबला रक्षत सर्वकामप्रदायिनी गुल्फयोर्नारसिंहि च पादपृष्ठे तु तेजसि पादाङ्गुलेषु श्रीरक्षत पादस्थलवासिनी नखान् दंष्ट्राकराली च केशाश्ये वर्ध्वकेशने रोमकूपेषु कुबेरी त्वञ्च वागीश्वरी तथा रक्तमज्जावसामंसनस्ति मेधासि पार्वती अंतराणि कालरात्रिश्च पित्तञ्च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखे नखज्वालमवेद्या सर्वसन्दिशो शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धि रक्षण मे धर्मधारिणी प्राणापाणो तथा व्याणमुदानं च समाणकं वज्रहस्ता च मे रक्षत प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्वं रजस्तमश्चैव रक्षन् नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी
यश कीर्तिश्च लक्ष्मीश्च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षत पशून् मे रक्ष चण्डिके पुत्रान् रक्षन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पंथाणं सुपथा रक्षण मार्गं क्षेम करी तथा राजद्वारे महालक्ष्मीर्विजया सर्वथा स्थिता राज रक्षाहीणं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशने पद्मैकं न गच्छेतु यदि शेषुं भवात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजया सर्वकामिकाः यन्यञ्चिन्मयते कामं तन् तन् प्राप्नोति निश्चितं परमेश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्य संग्रामेष्व पराजिताः त्रैलोक्य तो भवेत् पूज्य कवचेनावृता पुमान् इदं देव्या कवचं देवानामपि दुर्लभं य पठित प्रयतो नित्यं त्रिसन्धं श्रद्धयान्विताः देवी कला भवेत्यस्य त्रैलोक्येष्व पराजिताः जीवेत् वर्षशतं सागरमपमृत्युविवर्जिताः नश्यन्ति व्याधयः सर्वे लुता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं या चापि यद्विषाम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेश्वराश्चैव जलजाश्वोपदेशिकाः सहजा कुलिजा माला डाकिनी शाकिनी तथान्तरिक्षरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाश्च यक्षगन्धर्व रक्षसाः ब्रह्मरक्षसवेताला कुष्माण्डा भैरवादयाः नश्यन्ति दर्शनास्तस्य कवचैरति संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा सशेल्व यावद् भूमण्डलं धत्ते सशेल्वनकाननं तावत् तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रिकी देहान्ते परमं स्थानं यत् सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसदतः लभते परमं रूपं शिवेन सह मोदते ॐ मा देव्या कवचं मा अथ अर्गलास्तोत्रम् ओमस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुर्षिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्री जगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगाः ओम नमः चण्डिकायै मार्कण्डेय उवाच ओम जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमोस्तुते जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय जय वर्ग सर्वगते देवी कालरात्रि नमोस्तुते मधुकैटभ भविद्रावि विधातृवर्दे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि महिषासुरनिर्नाशि भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि दिशो जहि रक्तबीजवदे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि दिशो जहि वन्दिताग्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि अचिन्तरूपचरित्रे सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि स्तुवद्भ्यो भक्तिपूर्वत्वां चण्डिके व्याधिनाशने रूपं देहि जयं देहि यशो देहि दिशो जहि चण्डिके सततं ये त्वाम् अर्चयन्ति ह भक्तितः रूपं देहि जयं देहि यशो देहि दिशो जहि देहि सौभाग्यम् आरोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिशो जहि विदेहि द्विषतां नाशं विदेहि बलमुच्चकेहि रूपं देहि जयं देहि यशो देहि दिशो जहि विदेहि देवी कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि दिशो जहि सुरासुर शिररत्ननिगृष्टचरणेऽम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि दिशो जहि प्रचण्डदैत्यदर्पगणे चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि दिशो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि हिमाचल सुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि इंद्रानिपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी प्रचंड दौर्दंड दैत्यदर्प विनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी भक्तजनोद्दाम दंतानंदादयोम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्ग संसार सागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती संख्या वरमाप्नोति सम्पदम् ओम देव्या अर्गला स्तोत्रम् अथ कीलकम् ओम अस्य श्री कीलकमन्त्रस्य शिव ऋषिः अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तशती पाठङ्गत्वेन जपे विनियोगाः ओम नमः चण्डिकायै मार्कण्डेय उवाच ओम विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे
श्रेयप्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजायिना मन्त्राणामविकीलकं सोऽपि क्षममवाप्नोति सततं जाप्य तत्पराः सिद्ध्यन्नुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रणौषधं तत्र न किञ्चिदपि विद्यते विद्या विना जाप्येन सिद्धेत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तश्च गुप्तं चकार सः समाप्तिर्न च पुण्यस्य तां यथावन्ययन्त्रणां सोऽपि क्षममवाप्नोति सर्वमेवं न संशयः कृष्णायां व चतुर्दश्याम् अष्टम्यां व समाहिताः ददाति प्रतिगृह्णाति नान्यतेषा प्रसीदति इत्यं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलिलां विधायेनां नित्यं जपति सस्फुटं स सिद्धसगना सोऽपि गन्धर्वो जायते नरः न चैवाप्यटतस्तस्य भयं क्वापि हि जायते नापमृत्युवशं याति मृत्यो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्य बुधैः सौभाग्यादिच यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुचकैः भवत्येव समग्रापि तथा प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्य आरोग्य संपदाः शत्रुहानि परो मोक्षस्तु एतेषां किञ्जनैः ॐ मा देव्या किलकस्तोत्रं मा अथ तंत्रोक्त रात्रिसूक्तम् ओं विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो रतुलां तेजसा प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि वषट्कार स्वरात्मिका सुधा त्वं क्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यान्योश्चर्या विशेषताः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयि तद्धार्यते विश्वं त्वयि तत्सृजते जगत् त्वयि तत्पाल्यते देवी त्वमत्सन्ते च सर्वदा विसृष्टसृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतेः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वञ्च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरीस्त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टि त्वं क्षान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी वानभूषुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्यभ्यस्तति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यश्च किञ्चित् क्वचिदस्तु सदसत्त्वाखिलात्मिकै तस्य सर्वस्य या शक्तिः सा त्वं किंस्तु यसे तदा यया त्वया जगत्सृष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नीता कस्त्वां स्तोतु महेश्वराः विष्णो शरीरग्रहणमहमीशान एव च कारितास्ते यतो तस्त्वां कस्तोतु शक्तिमान् भवेत् सा त्वमेस्त्वं प्रभावै स्वैरुदारदेवी संस्तुता मोहयतो दुरादर्शा वसुरो मधुकैटभौ प्रभोर्धञ्च जगत्स्वामिनीयतामश्युतो लोगोबोधश्चक्रियतामस्य हन्तु मेतो महासुरो रात्रिसूक्तम् ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा स्वाधात्री स्वाहा सुधा नमोस्तुतै या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः बोलो श्री महाकाली महालक्ष्मी महासरस्वती माता की जय। श्री दुर्गा जय नमः। अथ दुर्गा सप्तशती प्रथमोऽध्यायः विनियोगः। प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानं खड्गं चक्रगदेषु च परिघालं शूलं भुषुण्डी शिराय शङ्खं सदतिं करे श्रेणीनां सर्वाङ्गभूषावृतां नीलाश्माद्युतिमासपाददशकां सेवे महाकालिकां यामतस्तोतुसपिते हरो कमलजो हन्तुं मधुं कैटभम्। ॐ नमः चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुकततेष्टमः निशामय ततुत्पत्तिं विस्तरात् गततो मम महामायानुभावेन यथा मण्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वरोञ्चिघन्तरे पूर्वं चैत्रवंश समुद्भवः सुरथो नाम राजाभूत् समस्ते क्षतिमण्डले तस्य पालयता सम्यक् प्रजापुत्रा निवोरुसान् बभूवु शत्रुवो भूपा कोलाविन्द्वसिनस्तदा तस्य तैर्भवेत् युद्धमति प्रबलदण्डिनः
न्यूनेरपि सतिर्युद्धकोलाबिन्ध्वशिविर्जिताः तथा स्वपुरमायातो निजदेशाः दीपो भवताक्रान्तः स महाभागस्तैस्तदा प्रबलार्भिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कौशोबलं च पुरतं तत्रापि स्वपुरैततः ततो मृगया व्याजेन रथसाम्य सुभूपतेः एकाकी हय्यमहारुह्य जगाम गहनं वनं स तत्राश्रमं द्राक्षिद्विजवर्यस्तमेधसाः प्रशान्तश्वापदाकीर्णं मुनिशस्योपशोभितां तस्थौ कश्चित् स कालञ्च मुनिना तेन सत्कृतः इतश्चैतश्च विचरन् तस्मै मुनिवराश्रमे सोऽचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वै पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्तैरस्तैरसद्वृत्तै धर्मता पाल्यते न वा न जाने सप्रधानो मे शूरहस्ति सदा मदः मम वैरिवशं याता कान् भोगानुपलप्सते ये ममानुगता नित्यं प्रसादनभोजनैः अनुवृत्तिं ध्रुवन्तेद्य कुर्वन्त्यन्यं महीभृताम् असग्मग्वयशीलस्थैः कुर्वद्भिः सततं व्ययं सञ्चितासोति दुःखेन शयन् कोशो गमिष्यते एतश्चान्यश्च सततं चिन्तयामास पार्थिवः तत्र विप्रश्रमाभ्यासै वैश्यमेकं ददर्श सः सपृष्टस्तेन कस्त्वं भो हेतुश्च गमनात्रिकाः सशोकैव कस्मास्त्वं दुर्मणैव लक्ष्यसे इत्याकर्णवचस्तस्य भूपतैः प्रणयोदितां प्रत्युवाच सततं वैश्य प्रश्रयावनतो नृपां वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारिर्निरस्तश्च धनलोभाद साधुभिः विहीनश्च धनदारिर्पुत्रदाराय मे धनम् विहीनश्च धनिर्दारे पुत्ररादाय मे धनं वनमभाग्यतो दुःखिनिरस्तशाप्तबन्धुभिः सोऽहं न वेद्यि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां च चात्र संस्थिताः किन्नु तेषां गृहे क्षेममक्षेक्षं किन्नु साम्प्रतां कथं ते किन्नु सद्वृत्ता दुर्वृत्ता किन्नु मे सुताः राजोवाच येर्निरस्तो भवां लुब्धैः पुत्रदारार्दिभिर्धनैः तेषु किन् भवता स्नेहमनुबन्धाति मानसं वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः ये सत्यञ्च पितृस्नेहं धनलुब्धैर्निराकृताः पतिस्वजनदार्हं च हृदितेष्वेव मे मनः किमेतन्ना विजानामि जानन्यपि महामतै यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते निःश्वासो धर्मनश्चञ्च जायते करोमि किं यन्नमनस्तेष्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितो विप्रा तन्मुनिसमुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तुतो यथा न्यायं यथार्हं तेन संविदाम् उपविष्टो कथा कश्चित् शक्रतुर्वैश्य पार्थिवौ राजोवाच भगवन्स्त्वामहं प्रष्टुमिच्छामेकं वदस्व तत् दुःखाय जन्मे मनसा स्वचित्ता यततं विना मम त्वं गतराजस्य राजाङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमम् अयं च निकृता पुत्रैर्दारैर्भृत्तैः स्थितो जिजताः स्वजनेन च सत्यक्तस्तेषु हर्दि तथाप्यते एवमेष तथाहं च दाव्यप्यन्तितो दुःखितो दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि ममस्य च भवस्तेषा विवेकानन्दस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरे विषयश्च महाभागयातिश्चैवं पृथक् पृथक् दिवान्धा प्राणिना कैश्चिदात्रवन्धा तथा परे कैश्चिद्विधा तथा रात्रो प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यन् किन्तु तेन हि केवलं यतो हि ज्ञानिना सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्न तथोवयोः ज्ञानेऽपि सति पश्येतान् पतङ्गान् छन्वचञ्चुषु कनमोक्षादृतान् मोहात् पीड्यमानानपेक्षुधाः मनुष्या मनोज व्याघ्रसाभिलाषा सुतान् प्रतिलोभात् प्रत्युपकाराय नन्वेतान् किन्न पश्यसै तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयाकार्य योगनिद्रा जगत्पतैः महामाया हरश्चैषा तया सम्मोह्यते जगज्ञानिनामपि चेतांसि देवी भगवते हि सा बलादाकृष्य मोहाय महामाया प्रयश्यते तया विसृज्यते विश्वं जगते तश्चराचरं सैषा प्रसन्ना वरदान्नूर्णां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातने संसारबन्धुहेतुश्च सेव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यान् भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्त्याशकेन्द्विजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्त्वो ब्रह्म विदाम्बरा
ऋषिरोवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततां तथापि मत्तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्यापविधीयते योगनिद्रां यदा विष्णुर्जगते कारणविकृतैः आस्तिर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसरो घोरो विख्यातो मधुकैटभो विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माण्डमुद्य विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माण्डमुद्यतो स नाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतेः दृष्ट्वा तावसुरो चोग्रो प्रसुस्तञ्च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयः स्थितः विबोधनार्थाय हरिर्हरिनेत्रकृतालयां विश्वेश्वरं जगदात्रिं स्थितिसंहारकारिणीं निद्रां भगवती विष्णोरतुलां तेजसा प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि वषट्कारसुरात्मिका सुधा त्वं क्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यानुश्चर्य विशेषता है तमेव संध्या सावित्री त्वं देवी जननी परा त्वयि तत्हार्यते विश्वं त्वयि तत्सृजते जगत् त्वयि तत्पाल्यते देवी त्वमत्सन्ते च सर्वदा विसृष्टसृष्टरूपा त्वं स्थितिरूपा च पालनै तथा संवृत्तिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतेः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वम् ईश्वरीस्त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टि त्वं क्षान्तिक्षान्तरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभूषुण्डी परिगायुधा सौम्या सौम्यतराशेष सौम्यभ्यस्तति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यश्च किञ्चित् क्वचिदस्तु सदसत्त्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा या त्वया जगत्स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नेता कस्त्वां स्तोतुमिहेश्वराः विष्णो शरीरग्रहणमहम् ईशान इव च कारितास्ति यतो तस्त्वां कस्तोतु शक्तिमान् भवेत् सा त्वमेस्त्वं प्रभावै स्वैरुर्दारिर्देवी संस्तुता मोहयेतो दुरादर्शा वसुरो मधुकैटभौ प्रभुर्दञ्च जगत्स्वामिनियतामश्युतो लघुबोधशक्रियतामस्य हन्तुमेतो महासुरो ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदस्था विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभो नेत्रस्य नासिका बाहुरतयभ्यस्तथोरसाः निर्गम्य दर्शने तस्थो ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेः शयना ततः च ददृशे च तो मधुकैटभो दुरात्मानावतिवीर्यपराक्रमो क्रोधरक्तेक्षणावन्तुं ब्रह्माणं जनित्योद्यमो समुत्थाय ततस्ताभ्यां ययुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहर्णो विभुः ताव्यप्यतिबलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरस्मत्तो व्रियतामिति केशवां श्रीभगवानुवाच भविता मध्यं मे तुष्टो मम वध्यावुभावपि किमन्येन वरिणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहिन यत्रोर्वि सलिलेन परिप्लुता ऋषिरुवाच तथैत्युक्त्वा भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण वैच्छिन्य जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्य दिव्यास्तु भूया शृणु वदामि तै ऐं ओं मं जय जय मार्कण्डे पुराणे हि जगदम्बा अर्पणमस्तु यजमानस्य कामना सिद्धिरस्तु अथ द्वितीयाध्यायः विनियोगः ओं मध्यमचरित्रस्य विष्णुर्षिः महालक्ष्मीर्देवता उष्णिक्छन्दाः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदाः स्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थं मध्यमचरित्रजपे विनियोगाः ध्यानम् अक्षस्त्रपरशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसञ्च चर्मजलजं घण्टासुराभाजनं शूलं पाशुसुदर्शने च ददतिं हस्ते प्रसन्नाननां शैवै शैरिभमर्दिन्यमिह महालक्ष्मी सरोजस्थिताम् ॐ ह्रीं ऋषिरुवाच देवासुरमभुद्युद्धं पूर्णशब्द शतं पुरा देवासुरमभुद्युद्धं पूर्णमब्धशतं पुरा महिषेश्वराणामधिपे देवानां च पुरन्दरै तत्रासुरैर्महावीर्यर्देवसैन्यं पराजितं जित्वा च सकलान् देवान् निद्रोभून्महिषासुराः तथा पराजिता देव्या पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजो यथावृतं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशा कथयामासुर्देवाभिभवविस्तरं सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारांसाय स्वयमेवाधितिष्ठते स्वर्गा निराकृता सर्वे तेन देवगणा भुवि विचरन्ति यथामर्त्या महिषेन दुरात्मना एतद्वं कथितं सर्वममरारिविचेष्टितं शरणं वा प्रपन्नास्मो वदस्तस्य विचिन्ततां
इत्यं निशम्य देवानां वञ्चांसि मधुसूदना चकारकोपं शम्भुषा भ्रुकुटिकुटिलाननौ ततोऽधिकोपपूर्णस्य चक्रिणो वदनात् ततः निश्चक्राममहत्तेजो ब्रह्मणा शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तस्यैकं समगच्छत अतीव तेजसा कूटं ज्वलन्तमिव पर्वतं ददृशोस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेज सर्वदेव शरीरजम् एकस्तं तदभुन्नारि व्याप्तलोकत्रयं तुषा यदं भुषाम्भवं तेजस्तेना जायत तन्मुखं याम्येन च भवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चेन्द्रेण च भवत् वारुणेन च जङ्घोर्नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादतदङ्गुल्योर्कतेजसा वसुणां च कराङ्गुल्यो कुबेरेण च नासिका तस्यास्तु दन्ता सम्भूता प्रजापत्येन तेजसा नयनत्रितयं यज्ञै तथा पावकतेजसा भ्रुवो च सन्दयोस्तेजः श्रवणावनिलस्य चान्येषां चैव देवानां सम्भवस्तेजसां शिवा तथा समस्तदेवानां तेजोराशिसमद्भवां तां विलोक्य मुदां प्रापुरमरामहिषार्दिताः शूलं शूलादिनिष्कृष्य ददौ तस्य पिनाकदृक्चक्रं च दन्तवान् कृष्णसमुत्पाद्य स्वचक्रतः शङ्खं च वरुणा शक्तिं ददौ तस्य हुताशनः मारुतो दन्तवान् शापं बाणपूर्णे तथैषुधे वज्रमिन्द्रासमुत्पाद्य कुलिशादमराधिपः ददौ तस्य सहस्राक्षो घण्टामेरावताद् गजात् कालदण्डाद्यमो दण्डं पाशं चाम्बूपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मकमण्डलुं समस्तरोमकूपेषु रिञ्जरश्मिन् दिवाकरः कालश्च दन्तवान् खड्गं तस्याचर्म च निर्मलं शिरोदश्यामरं हारमजरै च तथाम्बरे चूडामणि तथा दिव्यं कुण्डलीकटकानि च अर्धश्चन्द्रं तथा शुभ्रं केयूरान्सरबाहुषो नूपुरो विमलो तद्वत् ग्रेवैकमणोत्तमम् अङ्गुलीयकरत्नानि समस्ता स्वङ्गुलीश च विश्वकर्मा ददौ तस्य परशुं चाति निर्मलम् अस्त्राण्येकरूपाणि तथा वेद्यं च दंशनम् अम्लान् पङ्कजां मालां शिरस्यूरसि चापराम् अदद्धजलधिस्तस्य पङ्कजं चाति शोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सूर्यापाणपात्रं धनाधिपः शेषेष सर्वनागेषु महामणि विभूषितां नागहारं ददौ तस्य धत्तेया पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोश्चै साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभूत चुक्षुभुः सकला लोका समुद्राश्च च कम्पिरै चचाल वसुधा चैलु सकलाश्च महीधरः जयति देवाश्च मुदा तामुचु सिंहवाहिनीं तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्तमूर्तयः दृष्ट्वा समस्तसंशुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुतस्तु हृदायुधः आकिमेदतिति क्रोधादभ्यश महिषासुराः अभ्यधावत तं शब्दमशेषैरसुरैर्वृताः सददर्श ततो देवीं व्याप्तलोकत्रयां तुषा पादाक्रन्तनतभुवं किरीटोलिखिताम्बरां शोभिताशेषपातालां धनुर्जानि स्वनिनतां दिशो भुजसहस्रेण समन्ताद्व्याप्तसंस्थितान् ततः प्रववृते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तिर्राधिपीतदिगन्तरं महिषासुरसेनानि चिक्षुराख्यो महासुराः युयुधे चामरश्चान्ये चतुरङ्गबलान्विताः रथानामयुतिरषड्भिरुदाग्राख्यो महासुराः अयुध्यता युतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुते रसिलोमा महासुराः अयुतानां शते षड्भिर्बाष्कुलो युयुधे रणैः गजवाजी सहस्रोघे रणिके परिवारितः वृतो रथ्यानां कोट्या च युद्धे तस्मिन् युद्धता विडालाख्ययुतानां च पञ्चाशद्भिर्ता युतैः युयुधे संयुगे तत्र रथानां परिवारिताः अन्ये च तत्रायुतशो रथनागा हयर्वृताः युयुधुः संयुगे दिव्या सह तत्र महासुराः कोटिकोटिसहस्रेस्तु रथानां दन्तिनां तथा हयाणां च वृतो युद्धे तत्राभुन्महिषासुराः तोमरे भिन्दिपालेश्वर शक्तिभिर्मुसलेस्तथा युयुधुः संयुगे देव्या खड्गे परशुपट्टिशैः कैश्चिक्षुपुः शक्ति कैश्चित् पाशांस्तथा परे देवी खड्गप्रहारेस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलीयेव प्रचिच्छेद निजशस्त्रास्त्रवर्षणे अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चैश्वरी सोऽपि क्रुद्धोदतसटो देव्यवाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासमुमोचय्यांश युद्धमाना रणेऽम्बिका तै एव सद्य सम्भूता गणाशतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः
अवादयन्तपटः न गणाशङ्खस्तथा परै मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवै ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिवेश्य शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् कैचिद्विधा कृतास्तेषु खड्गपातैस्तथा परे विपोतिता निपातेन गदया भुवि शैरतै वैमोष्या कैचिद्रुधिरं मुसलेन वृषं हताः कैचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसै निरन्तरा शरोघेन कृता कैचिद्रणाजरे शैनानुकारिणा प्राणान् मुमुचुस्त्रिदशार्दनाः कैशिञ्चित् बाहवश्चिन्न छिन्नग्रीवा सथा परे शिरांसि पेतुरन्येषां मन्ये मध्ये विदारिताः विच्छिन्नजङ्गास्तौ परे पेतुर्व्यां महासुराः एकभाव्यक्षे चरणा कैचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिताः कबन्धा युयुधुर्देव्या गृहीतपरमायुधाः ननुरुतुषापरे तत्र युद्धे तुर्यलया शिरतः कबन्धाशन्ना शिरसाः खड्गशक्तुष्टिपानयाः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागैश्वर सुरेशवसुन्दरा अगम्या सा भवस्तत्र यत्राभूत्समहारणः शोणितोगा महानद्य सद्यस्तत्र प्रसुस्त्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां शनिनतन्महासैन्यमसुराणां तथाम्बिका शिन्नेशयं यथा वह्निस्तृणदारुणमहाचयं स च सिंहो महानादमत्सृजन्दुतकेसरः शरीरेभ्यो मरारिणाम् असुनीव विचिन्वति देव्या गणेशतेस्तत्र कृतं युद्धं महासुरैः तथेषां तु तुषुर्देवा पुष्पवृष्टिमुचो दिवि। ओम जय जय मार्कंडे पुराणे सत्यासन्तोः जगदम्बार्पणमस्तु यजमानस्य कामना सिद्धिरस्तु। अथ तृतीयोऽध्यायः। ओम ऋषुरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुराः सैनानि चिक्षुरा कोपाद्येयो योद्धुमथाम्बिकां स देवी शरवर्षेण ववर्ष समरे सुराः तथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदाः तस्य श्रुत्वा ततो देवी लीलयेव शरोत्करान् जघान् तुरङ्गान् बाणिर्यन्तारं चैव वाजनां चिश्रेद च धनुः सद्यो ध्वजं चाति समुश्रितां विव्याध चैव गात्रेषु छिन्नधन्वा नमाशुगैः सच्छिन्नधन्वा विरथो हताश्वाहत सारथिः अभ्यधावत तां देवी खड्गचर्मधरो सुराः सिंहमहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगान भुजैः सर्वे देवीमप्यति वेगवान् तस्याः खड्गो भुजं प्राप्य पफालनृपनन्दन ततो जग्राह शूलंसा कोपादरुणलोचनः चिक्षेप च ततस्तस्तु भद्रकाल्यां महासुराः जाज्वल्यमान तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदापतशूलं देवी शूलममुञ्चत तच्छूलं शततः तेन नीतं स च महासुराः हते तस्मिन् महावीर्यः महिषस्य च मोपतौ आजगाम गजारूढश्यामरस्त्रिदशार्दनः सोऽपि शक्तिमुमोषात् देव्यास्तामम्बिका द्रुतं ओङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्विताः चिक्षेव चामरशूलं बाणैस्तदपि सञ्चिनत तथा सिंहः समुत्पद्य गजकुम्भान्तरे स्थिताः बाहुयुद्धेन युयुधे तेन शस्त्रिदशारिणा युद्धमानो ततस्तोस्तु तस्मान्नागन् महीगतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक्कृताम् उदग्रशरणे देव्या शीलावृक्षादिविर्हताः दन्तमुष्टितलेश्चैव करालश्च निपातिताः देवी क्रुद्धा गदापाते शूर्णयामास चोद्धतं बाष्कलं भिन्दिपालिना बाणेस्ताम्रं तथान्धकम् उग्रस्यामुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी बिडालस्यासिना कायत् पातयामास वैशिराः दुर्धरं दुर्मुखं चोभो शरीर्निर्णयमक्षयम् एवं संशयमाणे तु स्वसन्ने महिषासुराः महिषेण स्वरूपेण त्रासयामास तान् गणान् कांस्यतुण्डप्रहारेण खुरक्षेपेस्तथा परान् लाङ्गुलताडिताश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांस्यतपरान्नादेन भ्रमणेन च निश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानिकमभ्यधावत सौसुराः सिंहं हन्तुं महादेव्या कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्य खुरक्षुन्न महितलाः शृङ्गाभ्यां पर्वतानुष्यान् चिक्षेप च ननाद च वेगभ्रमन्न विक्षुन्न महितस्य वैशर्यता लाङ्गुलेन हतप्शाब्धि प्लावयामास सर्वतः धृतशृङ्गविभिन्नांश खण्डं खण्डययोर्गणाः निश्वासानिलास्ता शतशो निपेतुर्नभसोचलाः इति क्रोधसमाद्माप
इति क्रोधसमाधमातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वदाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशं तं बबन्ध महासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृदै तथा सिंहो भवत्सद्यो यावत् तस्याम्बिकाशिरः छिन्नति तावत् पुरुषः खड्गपाणिरदृश्यत तथैवाशु पुरुषं देवी चिष्येद सायिकैः तं खड्गचर्मणा सार्धं तथा शोभुन्महागजाः करेण च महासिंहं तं चकर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरङ्कृतं ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्य सचराचरम् अतः क्रुद्धा जगन्माता चण्डिका पानमुत्तमं तपो पुनः पुनश्चैव जहाचारुणलोचना ननर्द चासुरसोऽपि बलवीर्यमदोदत्तः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् साचतान् प्रहितांस्तेन चूर्णयन्ति शरोत्करैः उवाच तं मदोद्धूतमुखरागाकुलाक्षरान् देवी उवाच गर्ज गर्ज क्षणं मूढमधु यावत् पिबाम्यहं मया त्वयि हतित्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाचैव मुक्ता समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमुताडयत् तथा सोऽभिपदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्तैवासीत् देव्या वीर्येण संवृताः अर्धनिष्क्रान्तैवासो युध्यमानो महासुरः तया महासेना देव्या शिरश्चित्वा निपातिताः ततो हाः कृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जग्मो सकला देवतागणाः तुष्टुभुस्तां सुरां देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरोगणाः। ओम जय जय मार्कंडे पुराणे हि जगदम्बार्पणमस्तु यजमानस्य कामना सिद्धिरस्तु। अथ चतुर्थोऽध्यायः। ओम ऋषिरुवाच शक्रादयासुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च दिव्या तान् तुष्टुभु प्रणतिनं ऋषिरोधरान् स वाङ्मेहि प्रहर्षपुलकोद्गमचारुदेहाः देव्या यया तद्विदं जगदात्मशक्त्या निशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नता स्म विदधातु शुभानि सा नः। यस्याः प्रभावमतुलं भगवानन्तो ब्रह्म हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्री स्वयं सुकृतनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नता स्म परिपालय देवी विश्वां किं वर्णयामास तव रूपमचिन्तमेतत् किञ्चातिवीर्यमसुरशयकारि घोरे किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञास्य हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा स्वे पितृगणस्य च तृप्तिहेतुरुचार्यसे त्वमत एव जने स्वधा च या मुक्तिहेतुर्विचिन्त्यमहाव्रतात्वम् अभ्यससे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्गजूषां निधानमुद्गितरम्यपदपाठपाठवतां च सान्मां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्थिहन्त्री मेधास्य देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसारणोरसंगा श्रीकैटभभारिहृदैककृतादिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईर्षत्साहसममलं परिपूर्णचन्द्र बिम्बानुकारी कनकोत्तमकान्तिकान्तमत्यद्भुतं प्रहृत्यमत्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकरालमुद्यश्य शाकं सदच्छवि यन्न सद्याः प्राणान् मुमोच महिषस्तदतीव चित्रं कैर्जिर्वतैः कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदनुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य तैः सम्मता जनपदेषु धनानि तेषां यशासि न च सिदति धर्मवर्गाः धन्यास्तेव निवृत्तात्मजवृत्त्यदारा येषां सदाभ्युदयिता भवति प्रसन्ना धर्माणि देवी सकलानि सदैव कर्मा नित्यादृता प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदानं देवी तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतिव शुभां ददासि दारिद्र्यदुःखः भयहारिणिका त्वदन्यस्वरूपकारकरणाय सदाद्रचित्ता
एभिर्हते जगदुपेति सुखं तथैति कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दिवं प्रयान्तो मत्वेति नो नमहितान् विनिहंसि देवी दृष्टेव किन्न भवति प्रकरोति भस्मा सर्वासुरान्नरीषु यत् प्रहिनोषि शस्त्रान् लोकान् प्रयान्तु रिपुवोपैः शस्त्रपूता इत्यं मतिर्भवति तेष्वपि तेति साध्वी खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवाहिन दृशो सुराणां यन्नागता विलयमंशुमदिदुण्डखण्डयोग्याननां तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवी शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यञ्जरहन्त्रुरतदेव पराक्रमाणां वैरीष्वपि प्रकटितेव दया त्वयितां केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिगोत्र चित्ते कृपा समनिष्ठुरता च दृष्टा त्वय्येव देवी वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशिनिन त्रातं त्वया समनुमूर्धनितेऽपि हत्वा नीता दिवां रिपुगणा भयमप्यपास्तमस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वरेण न पाहि चापजन्यानि स्वरेण च प्राच्यां रक्ष प्रतिष्ठां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्यविचरन्ति ते यानि च तीर्थघोराणि ते रक्षास्मान् सता भुवान् खड्गशूलगदानि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गिनि ते रस्मान् रक्ष सर्वतः ऋषुरोवाच एवं स्तुता सुरैर्देवै कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्ते स्त्रीदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखी समन्तात् प्राह प्रसाद सुमुखे समस्तान् प्रणतान् सुरान् देव्योवाच व्रियतां त्रिदशा सर्वै यदस्मत्तुभिवाञ्छितां देवाऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदहं निहता शत्रुरस्माकं महिषासुराः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी संस्मृता त्वन्नो हिंसेता परमापदाः यशमर्तास्तवरेभिस्त्वां स्तुष्यन्तमललाननै तस्य वित्तर्दिविभवैर्धनदारादिसम्पदां वृद्धे स्मत्प्रसन्नात्वं भविता सर्वदाम्बिके ऋषिरुवाचीति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हितानुरूपा इत्येतकथितं भूपसम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहिते शनै पुनश्च गौरीदेहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ओम जय जय मार्कंडे पुराणे सत्यासंतुः जगदम्बार्पणमस्तु यजमानस्य कामना सिद्धिरस्तु। अथ पंचमोऽध्यायः विनियोगः होमस्य उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवतानुष्टुप् छन्दाः भीमाशक्तिः ब्राह्मरी बीजं सूर्यस्तत्त्वं सोमवेदाः स्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगाः ध्यानं घण्टाशूलहलानि शङ्खमुसले शक्रं धनुं सायकं हस्ताब्जैर्दधतीं घनान्तविलसश्चित्तांशुतुल्यप्रभां गौरीदेहसमद्भवां त्रिजगतां मादारभूतां पूर्वा मन्त्रसरस्वती मनोभजे शुम्भादिदैत्यार्दिनीम् ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः त्रैलोक्यं यज्ञवागचरता मदबलाश्रया ताविव सूर्यतां तद्वदधिकारं तथेन्दवां कुबेरमथियाम्यां च चक्राते वरुणस्य च ताविव पवनर्धिं च चक्रतुर्वन्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्या पराजिताः रथाधिकारस्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवी संस्मरत्य पराजितां तयास्माकं वरो दत्तो यथापत्सु स्मृताखिलः भवतां नाशयिष्यामि तत्क्षणात् परमापदाः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतिष्ठुवुः देवाऊचुः नमो देवे महादेवे शिवायै सत्तं नमः प्रकृते भद्राय नियता प्रणता स्मतां रुद्राय नमो नित्याय गौर्यै धात्रै नमो नमः ज्योत्स्नाय चन्द्ररूपिण्ये सुखायै सततं नमः कल्याणे प्रणतां वृद्धै सिद्धै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मै शर्वान्विते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः या देवी सर्वभूतेषु अति तस्मिन् सौम्या
अतिसौम्यातिरुद्राय नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देवी कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायते शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैत्यनित्य विधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शांतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शांतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कांतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रांतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इंद्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्य व्याप्तिदेव्यै नमो नमः। चित्तरूपेण या कृष्णमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुता सुरैर्पूर्वमभीष्टसंश्रया तथा सुरेन्द्रदिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यविहन्तु चापदाः। या साम्प्रतं चोद्यदेत्यतापितैरस्माभिरीशा च सुरैर्नमस्यतै या चत्स्मृता तत्क्षणमेव हन्तिनाः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययो तो ये जान्वया नृपनन्दन साब्रवीत्तान्सुरान् सभ्रुर्भवद्भिस्तूयते त्रका शरीरकोशस्तस्यास्य समद्भूता ब्रविष्यव। स्तोत्रं ममेतत् क्रियते शुम्भदैत्य निराकृतैः देवैः समेते समरे निशुम्भेन पराजितैः। शरीरकोशस्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायान्तु कृष्णाभूत्सापि पार्वती। कालिकेति समाख्यात हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं विप्राणां सुमनोहरं ददर्श चण्डो मुण्डस्य भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा। काप्यस्ते स्त्रीमहाराज भासयन्ति हिमाचलं देवता दृक्कुचिद्रूपं दृष्टं केनचिदुत्तमं। ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर श्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्रतां भवान् द्रष्टुमर्हति। यानि रत्नानि मनयोगजाश्वादिनि वै प्रभो त्रैलोक्य तु समस्तानि साम्प्रतं भान्ति ते ग्रहे। ऐरावतः समानितो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोश्चै शर्वाहयाः विमानमहंससंयुक्तम् एतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानितं यदास्ति द्वैदशोद्भुतं। निधिरेश महापद्म समानीतो धनेश्वरात् किञ्चिक्लीनि ददौ चाब्धिर्मालां मम्लां न पङ्कजां। छत्रं तैवारुणं गेहि काञ्चनस्त्रावि तिष्ठति यथाहं सन्दनवरो यः पुरासीत् प्रजापतेः। मृत्योरुत्क्रान्तिदा नाम शरीरारीश मृत्योरुत्क्रान्तिदा नाम शक्तिरीश त्वया ऋता पाशापसलिलराजस्य भ्रातुस्तव परिग्रहे। निशुम्भस्याब्धिजातस्य समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशोषे च वाससे। एवं दैत्येन्द्ररत्नानि समस्तान्यरतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्यगृह्यते। ऋषुरुवाच निशम्येति वचा शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवां दूतं देव्या महासुराम्। इति चेति च वक्तव्या सा गत्वा वचनान् मम तथा
यथा चाभ्येति सम्प्रीत्य तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलो देशेति शोभने सा देवी तां तथा प्राह लक्ष्मणं मधुरया गिरा दूतवाच देवी दैत्येश्वरा शुम्भ त्रैलोक्ये परमेश्वराः दूतोऽहं प्रेषितस्तेन वत्सकाशमिहागताः अव्याहताज्ञ सर्वासु या सदा देवयोनिषो निर्जिताखिलदैत्यारि सा यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवी वशानुगाः यज्ञभागनहं सर्वानुपाश्रामि पृथक् पृथक् त्रैलोक्यवररत्नानि मम वशान्न शेषताः तथैव गजरत्नं च रत्वा देवेन्द्रवाहनं शिरोदमथनोद्भूतमश्वरत्नं ममामरेः उच्चै श्रवसंसज्ञं तत्प्रणिपत्य समर्पितां यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवीं लोके मन्यामहे वयं सा त्वस्मानुपागश यथो रत्नभुजो वयं मां वाजित ममानुजं वापि निशुम्भमुर्विक्रमं भजत्वं चञ्चलापाङ्गे रत्नभूता शिवै यताः परमेश्वर्यमतुलं प्राप्स्यते मत्परिग्रहात् तद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रजाय ऋषिरुवाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती निद्राय इदं धार्यते जगत् देवी उवाच सत्यमुक्त त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपति शुम्भो निशुम्भश्चापि तादृशाः किन्त्वत्र यत् प्रतिज्ञातं मिथ्या तत् क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तथा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुराः मां जित्वा किञ्चरेणात्र पाणिगृह्णन्तु मे लघु दूतवाच अवलिप्तांशमेव त्वं देवी ब्रूहि ममाग्रतः त्रैलोक्येका पुमांश्रेष्ठैदग्रे शुम्भः निशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवान् वेयुधे तिष्ठन्ति सम्मुखे देविकी पुनः स्त्री त्वमेकिका इन्द्राद्या सकला देवास्तस्तुर् येषां न संयुगै शुम्भादीनां कथं तेषां स्त्रीप्रयासि सम्मुखं सा त्वं गच्छ मयो वोक्ता पार्श्वं शुम्भ निशुम्भयोः केशाकर्षण निर्धूता गौरवमागमिष्यसे देवी उवाच एवमेतद्बले शुम्भो निशुम्भश्चाति वीर्यवान् किं करोमि प्रतिज्ञामि यदनालोचिता पुरा सत्वं गच्छ मयोक्तं ते यदेतत् सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय सचयुक्तं करोतु तत् ओम जय जय मार्कंडे पुराणो जगदम्बार्पणमस्तु यजमानस्य कामना सिद्धिरस्तु। श्री दुर्गा माता की जय। अथ षष्ठमोऽध्यायः। ऋषिरुवाच इत्याकर्णवचो देव्या स दूतोऽमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट् ततः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं हि धूम्रलोचनाशु त्वं स्वसैन्ये परिवारिताः तमानयन् बलान् तुष्टां केशाकर्षण विबलां तत्परित्राणदा कैश्चिद्यदि वो तिष्ठते पराः स हन्तव्यमरो वापि यक्षो गन्धर्व इव वा ऋषिरुवाच तेनाज्ञप्यस्तथा शीघ्रं स दैत्यो धूम्रलोचनाः वृता षष्ठसहस्राणाम् असुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवी तुहिनाचल संस्थितां जगादौष्य प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रत्याद्य भवति मद्भर्तारमुपैष्यते ततो बलान्नियामेष केशाकर्षण विवलां देवी उवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृताः बलान्यसि मामेवं तथा किन्ते करोम्यहम् ऋषिरुवाच इत्युक्ता सौभ्यधावत्तामसुरो धूम्रलोचनाः हुङ्कारेणेव तम्भस्म सा चकराम्बिका तताः अथा क्रुद्धं महासैन्याम् असुराणां तथाम्बिका ववर्ष सायिकैस्तीक्ष्णैस्तथा शक्तिपरश्वदैः अधोधूतसटाकोपात् कृत्वा नादं सुभैरवं पपाता सुरसेनायां सिंहो देव्या स्ववाहनः कांक्षितकरप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चादरैनान्यान् स जगान महासुरान् केषाञ्चित् पाटयामास नखे कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विषन्नबाहुशिरसा कृतास्तेन तदापरे पपोच रुधिरां कोष्ठादन्येषां दूतकेसरः शनिन तद्बलं सर्वं शयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च शयितं कृष्णं देवी केसरिणा ततः चकोपदैत्याधिपतिः शुम्भः प्रस्फुरितादरः अज्ञापयामास चतो चण्डमुण्डो महासुरो हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गत्वा च सा समानीयतां लघुः
एषैष्वाकृष्य बद्ध्वा वा यदि वा संशयो युधि तदा शेषायुधे सर्वैर्सुरैर्विनिर्हन्यताम् तस्यां हतायां दुष्टायां सिंह च विनिपातते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा ताम् अथाम्बिकाम्। ओम जय जय मार्कंडे पुराणे सत्या संतु जगदम्बा अर्पणमस्तु यजमानस्य कामना सिद्धिरस्तु। बोलो श्री जगदम्बा माता की जय। अथ सप्तमोऽध्यायः। ओम ऋषिरुवाच आज्ञाप्यास्ते दैत्या चण्डमुण्डो पुरोगमाः चतुरङ्गबलोपेता ययुरभ्युदतायुधाः ददृशोस्ते ततो देवीमीषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासीधरास्तथान्ये तत्समीपगाः तथा कोपं चकारोश्चैरम्बिका तान् ऋण्प्रति कोपेन चास्या वदनम् अशीवर्णमभूत् तथा भ्रुकुटिकुटिलास्तस्य ललाटफलकादृतं कालिकरालवदना विनिष्क्रान्तासि पाशने विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपी शर्म पराधीना शुष्कमासान्ति भैरवा अतिविस्तारवदना जीवालनभीषणा निमग्ना रक्तनयना नादापुरितद्विमुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारिणमभक्षयत तद्बलं पार्ष्णिग्राहं कुशग्राहीयोद् घंटा समन्वितान् समादायिकहस्तेन मुखे चिक्षेप वारणान् तथैव योधं तुरगे रथं सारथिना सह निक्षिप्य वक्त्रे दर्शने शर्वयन्त्यतिभैरवाम् एकं जग्राह केशेषु रेवायामथ चापरं पादेनाक्रम्य चैवान्यं रसान्यमपोतयत् तैर्मुक्तानि च शस्त्राणि महस्त्राणि तथासुरैः मुखेन जग्राह रुषा दर्शनेर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्दा भक्षयश्चान्यान्नाश्चाताडयत् तथा आसीनान्यहता कैश्चित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा शनिन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डो विदुद्रावतां कालीमतिभीषणां शरवर्षैर्महाभीमेर्भीमाक्षिं तां महासुराः छादयामास चक्रेश्च मुण्डाक्षिप्ते सहस्रशः तानि चक्राननेकानि विषमानानि तन्मुखं बभुर्यथार्कबिम्बानि सुबुहुनि गणोदरं ततो जहासा तिरुषा भीमं भैरवादिनी कालिकरालवक्त्रान्त दुर्दर्श दशनोज्ज्वला उत्थाय च महांसि हम देवी चण्डमधावत गृहीत्वा चास्यकेशेषु शिरस्तेनांसिरञ्चिनत् अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डनिपातितं तमप्यपातयद् भूमसा खड्गाभिहतं वृषा अथ शेषं तथा सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डे च सुमहावीर्यं दिशो भेजे भयातुरां शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रमभ्येत चण्डिकां मया तवात्रोपहृतो चण्डमुण्डो महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसे ऋषिरुवाच तवानीतो ततो दृष्ट्वा चण्डमुण्डो महासुरो उवाच कालीं कल्याणि ललितं चण्डिकावचः यस्माच्चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। ओम जय जय मार्कंडे पुराणे ही सत्या संतो जगदम्बा अर्पणमस्तु यजमानस्य कामनाः सिद्धिरस्तु। बोलो श्री महासरस्वती माता की जय। अथ अष्टमोऽध्यायः। ओम ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु शयितेषु असुरेश्वराः तथा गोपपराधीन चैता शुम्भप्रतापवाणोद्योगं सर्वसेनान्यां दैत्यानामधिदेशः अद्य स्वबलेर्दैत्या शरशीतिरुदायुधः कम्बूणां चतुरशीतिनिर्यान्तु स्वबलेर्वृताः कोटिवीर्यानि 50 असुराणां कुलानि वै 100 कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कालकादौरदामौर्या कालकेयस्तथा सुराः युद्धाय सज्जनिर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्य सुरपते शुम्भो भैरवशासनाः निर्जगाममहासैन्यसहस्रैर्बहुभिर्वृताः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं जास्वने पूरयामास धरणे गगनान्तरं तथा सिंहो महानादमतीव नृपा घंटास्वरेण तन्नादमम्बिकां चोपभृंयत धनुर्चासिंह घंटानां नादापुरितद्विमुखः निनादैर्भीषणे काली जिज्ञे विस्तारिणाननाथं निनादमुपश्रुत्य दैत्यसैन्य चतुर्दिशां देवी
देवी सिंहस्तथा काली सरोषे परिवारिताः इतस्मिन् तरे भूपविनाशाय सुरद्विषां भवायामरसिंहाणामतिवीर्यबलान्विताः ब्रह्मेषु गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपेश्चण्डिकां ययोः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलो आयाता ब्रह्मणा शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्ति गरुडोपरि संस्थिता शङ्खचक्रगदा शर्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिसाप्याययौ तत्र वाराहि विभ्रति तनं नरसिंहस्त्वविभ्रति सदृशं वपुः प्राप्ता तत्र स्तटाक्षेपक्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवेन्द्रि गजराजौ परिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा तथा परिवृतस्ताभिरीशानो देवशक्तिभिः अन्यन्तामसुरा शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात् विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलमीशानमपराजिता दूतत्वं गश्य भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितो ये चान्यदानवस्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवा सन्तो हविर्भुजाः यूयं प्रयात पातालं यदि जीवितुमिच्छता बलावलेपादत चेद्भवन्तु युद्धकाङ्क्षिणः तथा गच्छत तृप्यन्तो मश्शिवापिशितेन वाः यतो युनियोक्तो दौत्येन तया देव्या शिवा स्वयं शिवदूतीति लोकेऽस्मिन् सता सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुराः अमर्षापुरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्त्युष्टिवृष्टिभिः वर्षा रुद्यतामर्षास्तां देवी ममरारयाः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिष्यति लीलयद्माता धनुर्मुक्तिर्महेषुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोदितान् शारिन् कुर्वती वैश्चरत्वता कमण्डलो जलाक्षेपहतवीर्यान् हतोजसः ब्रह्माणि चाकरो शत्रुन् येन स्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जगानुकौमारी तथा शक्त्यातिकोपना इन्द्रिकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिता पृथ्व्यां रुद्रोग्रप्रवर्षणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्यानपतं चक्रेण च विदारिताः नखैर्विदारितांशान्यान् भक्षयन्ति महासुरान् नारसिंह चचाराजो नादापूर्णदिगम्बरा चण्डाट्टहास्यरसुरा शिवदूत्य विदूषिताः पेतु पृथिव्यां पतितांस्तांशकादात् सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्टाभ्युपायर्विविधैर्नैषुर्देवारिसैनिकाः पलायन् परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुराः रक्तबिन्दुर्यदा भूमपतस्तस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुराः युयुधेत सगदापानिरिन्द्रशक्त्या महासुराः ततश्चेन्द्रिसोज्रेण रक्तबीजमताडयत् कुलेशेन हस्तस्याशु बहुसहस्रावशोणितं समुतस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः समुत्पस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्ता पतितास्तस्य शरीराद् रक्तबिन्दवः तावन्ता पुरुषा जातास्तद्वीर्यबलविक्रमः तेऽपि चापि युयुधुस्तत्र पुरुषा रक्तसम्भवः समं मातृभिरुत्युग्रशस्त्रपातात् भीषणं पुनश्च वज्रपातेन शतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चेनं चक्रिणाभिजगानः गदया ताडयामास ऐन्द्रितमसुरेश्वरां वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगानुकौमारी वाराहि च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरां स चापि गदया दैत्य सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुराः तस्याः तस्य बहुधा शक्ति शूलादिविर्भुवि पपातियो वे रक्तोघेस्तेन सञ्चतुषोऽसुराः तेषासुरासुरसम्भूतिरसुरैः सकलं जगत् व्याप्तमासीत् तो देवा भयमा जग्मुरुत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सरत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु
शस्त्रपादसम्भूतं रक्तबिन्दुन्महासुरान् रक्तबिन्दौ प्रतिशत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चररणे यदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यक्षीणरक्तो गमिष्यते भक्षय्य भक्षमाणास्त्वया चोग्राणाश्चोत्पत्सन्ति चापरै इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतां मुखेन काले जगृहे रक्तबीजस्य शोणितां ततो सा वा जगानाथ गदया तत्र चण्डिकां न चास्सा वेदनां चक्रे गदा पातोल्पिकामपि तस्या हतस्य देहात्तो बहु शुस्रावशोणितं यतस्ततस्त्वद्वक्रेण चामुण्डा सम्प्रतिष्यते मुखे समुद्गता यस्या रक्तपातान् महासुराः तान् शखादात चामुण्डा पपो तस्य च शोणितं देवी शूलेन वज्रेण बाणेरस्भिरष्टभिः जघान रक्तबीजन्तं चामुण्डा पीतशोणितां सबपात महीपृष्ठे शस्त्रसङ्गसमाहताः निरक्तस्य महीपाल रक्तबीजो महासुराः ततस्तहर्षमतुलमवापुस्त्रिदशानुरूपा तेषां मातृगणो जाता ननर्तासृग्मदोतुताः। ओम जय जय मार्कंडे पुराणे जगदम्बार्पणमस्तु यजमानस्य कामना सिद्धिरस्तु। बोलो श्री दुर्गा माता की जय। अथ नवमोऽध्यायः राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवदाश्रितां भूयश्चैषामहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्मन् शुम्भश्चातिकोपवान् चकार शुम्भो यत्कर्मन् शुम्भश्चातिकोपणः ऋषुरुवाच चकार कुपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतश्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन् निशुम्भोत मुख्ययासुरसेनया तस्यागर्तस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दुष्टोष्टपुटा क्रुद्धा हन्तुं देवीमुपाययोः अजगाम महावीर्य शुम्भोऽपि स्वबलैर्वृताः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं मातृभिः ततो युद्धमतीवासी देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः शिष्येदांस्तांशरास्ताभ्यां चण्डिकास्त्वशुरोत्करैः ताडयामास चाङ्गेषु शस्त्रोघेरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन् मूर्धनि सिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवीशूरप्रेण सिमोत्तमं निशुम्भस्याशु चर्मचाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिशिक्षेपसोऽसुराः ताम्यप्यस्य द्विधा चक्रे चक्रेणाभिमुखागतां कोपाद्मात् निशुम्भोतु शूलं जगरः दानवः आयातां मुष्टिपातेन देवी तश्चाप्यचूर्णयात् आविद्यात् गदां सोऽपि चिक्षेपचण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता तथा परशुहस्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणोगे रपातयत भूतले तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भरातर्यतिव संक्रुद्धं प्रययौ हन्तुमम्बिकां सरतस्तथात्युश्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभूनवाः तमायान्तं समालोक्य देवी शङ्खमवादयत् च शब्दं चापि धनुषकारातिव दुस्सहं पूरयामास गकुभो निजघण्टास्वरेण च समस्तदैत्यसेनानां तेजोवदविधायिना ततः सिंहो महानादै त्याजिते महामदैः पूरयामास गगनं गां तथैव दिशो दश तथा काली समुत्पत्य गगनं श्मां ताडयत्कराभ्यां तन्निनादेन प्राक्स्वनास्ते इति रोहिताः अट्टाट्टहाटमशिवं शिवदूती चकारः ते शब्दे रसुरास्त्रैस्तु शुम्भं कोपं पराययो दुरात्मस्तिष्ठतिष्ठति व्याजहराम्बिका यदा तदा जयत्यभिहितं देवैरेकाशु संस्थितैः शुम्भेनागत्य शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वन्यकूटा भासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनिस्वनो घोरो जितवान् वनिपते शुम्भमुक्तांशरान् देवी शुम्भस्तत्प्रतिघातक शुम्भमुक्तांशरान् देवी शुम्भस्तत्प्रति शुम्भस्यामुक्तांशरान् देवी शुम्भहस्तान् प्रतांशरान् चिषेद स्वशरैरुग्रे शतशोतं सहस्रशः तथा सा चण्डिका क्रुद्धा शूलेनाभिजगानताम् स तदा विहतो भूममूर्छितो निपपातः ततो निशुम्भ सम्प्राप्य चेतनामात्तकार्मुकः जगान शरीरदेवीं कालीं केसरिणीं तथा पुनश्च कृत्वा बाहुना मयुतं धनुजैश्वरः चक्रायुद्धेन दितिज साधयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशने चिषेदतानि चक्राणि स्वशरे सायकांशतान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वे हन्तुं दैत्यसेना समावृताः तस्यावदत एवाशु गदां चिषेद चण्डिका खड्गेन तिष्यतधारेण स च शूलं समाददै शूलहस्तं समायान्तं निशुम्भम् अमरार्दनं
हरदेवी व्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्नि श्रुतो पराः महाबलो महावीर्यस्तिष्ठति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस स्वनवत्ततः शिरश्छेद खड्गेन ततो सावद् पतद्भुवि ततः सिंहश्चखादोग्रं दंष्ट्राक्षुण्ण शिरोधरान् असुरांस्तान् तथा काली शिवदूति तथा परान् कौमारीशक्ति निर्भिन्ना कैशिन्येश्वर महासुराः ब्रह्माणि मंत्रपूतेन तोये नान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना पेतुस्तथा परे वाराहितुण्डघातेन कैशेश्वरणीकृता भुवि खण्डन खण्डन च चक्रेण वैष्णव्यादानवाकृताः वज्रेण चन्द्रहस्ताग्र विमुक्तेन तथा परे कैशिद्विनेशुरसुराः कैशिन्नष्टा महाहवात् भक्षिता शापरे काली शिवदूति मृगाधिपे ओम जय जय मार्कंडे पुराणे सत्या संतु जगदम्बार्पणमस्तु यजमानस्य कामना सिद्धिरस्तु। बोलो श्री महाकाली माता की जय। अथ दशमोऽध्यायः। ओम ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलं चैव शुम्भं क्रुद्धो ब्रवीद्वचः बलावले पादुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युद्धयसि यातिमानिनी देवी उवाचैकवाहं जगत्यत्र द्वितीया का ममापरा पश्येता दुष्टमय्येव विशन्तो मद्विभूतयः तथा समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देवस्तनो जग्मो रेकेवासि तथाम्बिका देवी उवाच अहं विभूत्या बहुभिरीहरूपैर्यदा स्थिता तत्संहृतं मयि केव तिष्ठाम्याजस्थिरो ऋषिरुवाच तथा प्रवृत्ते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणां शरवर्षैषिते शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमबुद्धया सर्वलोकभयङ्करं दिव्यानस्त्राणि शतशो मुमुचे नान्यथाम्बिका भवञ्च तानि दैत्येन्द्रस्तत्प्रतिघातकर्तुभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरि भवञ्जलिलैवोग्रहुङ्कारोच्चारणादिभिः तथा शरशतेर्देवी माशादयत् सौसुराः सापि तत्कुपिता देवी धनुषेद चेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददै चेष्येद देवी चक्रेण तामप्यस्य करे स्थिताम् तथा खड्गमुपादाय शतचन्द्रं च भानुमत अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वराः तस्या पतत एवाशु खड्गं चिच्छेद चण्डिका धनुर्मुक्ते शितिर्बाणैर्शर्मशार्ककरामलम् हताश्वस्य तदा दैत्यच्छिन्नधन्वा विसारतिः जग्राहमुद्गरं घोरमम्बिका निधनोद्यताः चिच्छेदापततस्तस्य मुद्गरं निश्चितैः शरैः तथापि सोऽभ्यधावत्ता मुष्टिमुद्यम्य वेगवान् समुष्टिपातयामास हृदये दैत्यपुङ्गवः दिव्यास्तं चापि सा देवे तेलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपात महितले स दैत्यराजाय सहसा पुनरेव तथोचिताः उत्पत्य च प्रगरयोर्चैर्देवीं गगनमास्थिताः तत्रापि सा निराधारा युधै तेन चण्डिका नियुद्धं खे तदा दैत्यचण्डिका च परस्परं चक्रतु प्रथमं सिद्धिमुनिविस्मयकारकां ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेपधरणे तले सक्षिप्तो धरणे प्राप्य मुष्टिमुद्यम वेगिताः अभ्यधावतमुद्दुष्टात्मा चण्डिका निधनेशया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्वा शूलेन वक्षसे सगता सुपपातोर्व्यां देवी शूलाग्रवीक्षताः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वतां तथा प्रसन्नमखिलं हते तस्मिन् दुरात्मने जगत्स्वस्थमतीवाप निर्मलं चाभवन्नवः उत्पातमेघः शोल्काये प्रागा संस्थे शमं ययोः सरितो मार्गवाहिन्यस्तथान्यस्तत्र पातितै ततो देवगणा सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगोः अवादयंस्तथैवानिर्नृतुक्षाप्सरो गणाः बभूः पुण्यस्तथा वाताः सुप्रभो भूदिवाकराः जज्वल्लुषाग्नयाः शान्तः शान्तादिग्जनितस्वनाः। ओम जय जय मार्कंडे पुराणे सत्या सन्तु जगदम्बार्पणमस्तु यजमानस्य कामनाः सिद्धिरस्तु। बोलो श्री महाकाली माता की जय। एकादशोऽध्यायः। ओम ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रै सेन्द्रासुरावन्निपुरोगमास्तां कात्यायनीं तुष्टवरिष्ठलाभात् विकाशवक्त्राब्ज विकाशिताशाः देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमेश्वरी देवी चराचरस्य आधारभूता जगस्त्वमेका महीस्वरूपेण यथा स्थितासि
अपां स्वरूपस्थितया त्वयि तदाप्यायते कृष्णमलङ्घवीर्यै त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्यां समस्तास्तव देवी भेदाः स्त्रियः समस्ता जगता जगत्सु त्वय्येकया पुरितमम्बये तत्का ते स्तुतिः स्तव्यपरा परोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिने त्वं स्तुता स्तुतयेका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्तरति संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतो शक्ति नारायणि नमोस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते सृष्टिस्थितिविनाशानां शक्तिभूति सनातने गुणाश्रये गुणमये नारायणि नमोस्तुते शरणागतधीर्नाथ परित्राणपरायणे सर्वस्यार्ति हरे देवी नारायणि नमोस्तुते हंसयुक्तवानस्ते ब्रह्माणि रूपधारिणे घोषाम्भक्षरिके देवी नारायणि नमोस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिने माहेश्वरी स्वरूपेण नारायणि नमोस्तुते मयूरकुकुटवृत्ते महाशक्तिधरे नगे कौमारी रूप संस्थाने नारायणि नमोस्तुते शंखचक्रगदाशर्गग्रहित परमायुधै प्रसिद्ध वैष्णवी रूपे नारायणि नमोस्तुते ग्रहीतोग्र महाचक्रे दंष्टोद्धृत वसुंधरै वराहरूपिणे शिवे नारायणि नमोस्तुते नरसिंहरूपेण उग्रेण हन्तों दैत्यान् कृत्योद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोस्तुते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चेन्द्रे नारायणि नमोस्तुते शिवदूती स्वरूपेण हत दैत्य महाबले घोररूपे महारावे नारायणि नमोस्तुते दंष्टाकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टि स्वदे ध्रुवे महारात्रि महाविद्ये नारायणि नमोस्तुते मेधे सरस्वती वरे भूति भाब्रवी तामसि नियते त्वं प्रसीदेश नारायणि नमोस्तुते सर्वस्वरूपे सर्वशय सर्वशक्ति समन्विते बहिभ्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते तत्तेवदनं सौम्यं लोचनत्रये भूषितं पातु न सर्वभीतिभ्यः कात्यायनि नमोस्तुते ज्वालाकरालमत्तिपुरमशेषासुरसूदनं त्रिशूलं पातु नो भीतरभद्रकाली नमोस्तुते हीनस्ति दैत्यतेजांसि स्वनेना पुर्यया जगत् सा घंटा पातु नो देवी पापेभ्यो न सुतानि वा असुरासृक्शापङ्कं चर्चितस्ते करोज्ज्वलाः शुभाय खड्गो भवतु चण्डिके त्वां नतावयां रोगान् शेषान् पहंसि तुष्टारुष्टा तु कामान् सकलान् विष्टान् त्वामाश्रितान्न विपन्नराणां त्वामाश्रितायाश्रयतां प्रयान्ते एतत्कृतं यत्कदनं तु याद्य धर्मद्विषा देवी महासुराणां रूपैरनैकैर्बहुधात्ममूर्तिं कृत्वाम्बिके त्वत्प्रकुरोति कान्या विद्यासु शास्त्रेषु विवेकदीपैष्वादेषु वाक्येषु च कातुदन्या मम त्वगर्तेति महान्धकारे विभ्रामयाते तदतीव विश्वां रक्षांसि यत्रोग्रविशाश्च नागा यत्रार्योदस्यु बलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वां विश्वेश्वरीं त्वं परिपासि विश्वां विश्वात्मिका धारयसीति विश्वां विश्वेशवन्द्या भवती भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवी प्रसीद परपालय नोरिभीतिर्नित्यं यथासुरवधा धनुनैव सद्याः पापानि सर्वजगतां प्रशमं न याशो उत्पातपाकजनितांशमहोपसर्गान् प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासनामीडे लोकानां वरदा भवा देवी उवाच वरदाहं सुरगणा वरं जन्मनस्येषतः तं वृणुद्धं प्रयच्छामि जगतामुपकारकां देवाऊचुः सर्वबाधा प्रशमनं त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यमस्वद्वेरिविनाशनम् देवी उवाच वैवस्वन्तरे प्राप्त अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्यानुवत्पत्स्येते महासुरो नन्दगोपग्रहे जात यशोदागर्भसम्भवा ततस्तो नाशयिष्यामि विन्ध्याचलविन्यवासने पुनरप्यते रौद्रेण रूपेण पृथ्वीतले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान् भक्षयन्ताश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्तान् भविष्यन्ति दाडिमे कुसुमोपमाः ततो मां देवता स्वर्गे मृत्युलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्याम् अनावृष्टां मनम्भसे मुनिभिः संस्तुता भूमौ सम्भविष्यामि योनिजा तथा शतेन नेत्राणां निरीक्ष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनोजा शताक्षीमिति मां ततः
ततोऽहमखिलं लोकात्मात्मदेह समुद्भवैः भरिष्यामि सुराशाकेरावृष्टे प्राणधारकैः शाकम्भरीति विख्याति तदा यास्यामहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरां दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यते तदाहं भ्रामरं रूपं कृत्वा संख्येय षट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरां भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्यं यदा यदा बाधदानवोत्था भविष्यति तदा तदावतीर्याहं करिष्यामि संशयं मम। जय जय मार्कण्डे पुराणे सत्यासन्तु यजमानस्य कामनाः सिद्धिरस्तु। बोलो श्री महालक्ष्मी माता की जय। यथ द्वादशोऽध्यायः विद्युद्धा। ओम देवी उवाच एभिस्तवेश्य मां नित्यं स्तुष्यते या समाहिताः तस्याहं सकलां बाधां नश्यष्यामि संशयान् मधुकैटवनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वदं शुम्भनिशुम्भयोः अष्टम्यां वा चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम महात्म्यमुत्तमम् न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यं न च वेष्टवियोजनं शत्रुतो न भयं तस्य दस्तुतो वा न राजतः न शस्त्रानलतो योगात् कदाचित् सम्भविष्यति तस्मान् ममेतन्महात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परमं सत्ययनं हि तत् उपसर्गानुशेषांस्तु महामारी समोद्भवान् तथा त्रिविधमुत्पातं महात्म्यं शमयेन् मम यत्रैत पठ्यते सम्यक् नित्यमायतने मम सदा सदा न तद्विमोक्षामि सन्निधं तत्र मे स्थितं बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वम् अमितश्चरितम् उच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां तथा कृतां प्रतिशिष्यामहं प्रीत्या वन्यहोमं तथा कृतां शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममेतन्महात्म्यं श्रुत्वा भक्तिसमन्विताः सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममेतन्महात्म्यं तथा शोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भया पुमान् रिपवा संशया यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पूषां महात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नप्रदर्शने शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु महात्म्यं शृणुयान् मम उपसर्गाः शमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नरुभिर्दृष्टं सुस्वप्नमुपजायते बालग्राहविभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमं दुर्वृत्तनाम शेषाणां बलहानिकरं परं स रक्षभूतविशाक्षाणां पठनादिवनाशनं सर्वं ममेतन्महात्म्यं मम सन्निधिकारकं पशुपुष्पार्घधूपेश्च गन्धदीपेस्तथोत्तमैः विप्राणां भोजनैर्होमे प्रोक्षणीयैर्हर्निशम् अन्यश्च विविधैर्भोगे प्रदानैर्वत्सरणीय प्रीतिर्मे क्रियता सास्मिन् सकृत्सु चरिते श्रुते प्रीतिर्मे क्रियता सास्मिन् सकृत्सु चरिते श्रुते श्रुतं हरति पापानि तथा आरोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं जन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरिकृतं भयं पूषां न जायते युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतस्तास्तु प्रयच्छन्तु शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारिताः दस्युर्भिर्वा वृता शून्ये ग्रहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तभिः राज्ञा क्रुद्धेन चाज्ञप्तो वधो बन्धगतोऽपि वा आघूर्णितो वा वातेन स्थिता पोते महार्णवै अतत्सु चापि शस्त्रेषु सङ्ग्रामे वृषदारुणे सर्वबाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् ममेतश्चरितं नरो मुष्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दुरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच तत् इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तर्धीयत तेऽपि देवा निरातङ्का स्वाधिकारान् यथा पुरा यज्ञभागभुजा सर्वे चक्रुर्विनिर्हतारयाः
दैत्याश्च देव्या निहते शुम्भे देवारिपयुधि जगद्विध्वंसिनी तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषपातालमाययोः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगता परिपालनां तये तन्मूयते विश्वं शिव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टां वृद्धिं प्रयश्यते व्याप्तं तये तत्सकलं ब्रह्माण्डं मनुजेश्वर का महाकाल्य महाकाले महामारी स्वरूपया सेवकाले महामारी सेवा सृष्टिर्भवत्यजा स्थिति करोति भूतानां सेवकाले सनातने भवकाले नृणां सेवा लक्ष्मीर्वृद्धि प्रदाग्रहे सेवा भावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता संपूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांशमतिं धर्मे गतिं शुभामं। जय जय मार्कंडे पुराणे है सत्यासन्तु जगदम्बार्पणमस्तु यजमानस्य कामना सिद्धिरस्तु। श्री तुलजा भवानी माता की जयथ त्रयोदशोऽध्यायः। ओम ऋषिरुवाच एतत्ते कथितं भूपा देवी महात्म्यमुत्तमम् एवं प्रभावसा देवी अयेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेषा वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमिष्यन्ति चापरे तामुपेहि महाराज शरणं परमेश्वरीम् आराधिता सेवा नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचा श्रुत्वा सुरथा स नराधिपः प्रणिपत्य महाभागं तं ऋषिं संसितव्रतं निर्विन्नोति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुनैः सन्दर्शनार्थमम्बाया नन्दिना पुलिनः संसिताः स च वैश्यस्तपस्तैपे देवी सूक्तं परं जपन् तो तस्मिन् पुलिने देव्या कृत्वा मूर्तिं महामयी अहर्नां च कृतोस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारो यताहारो तन्मनस्को समाहितो ददस्तुस्तो बलिं चैव निजगात्रासुरक्षिताम् एवं समाधारयतो स्त्रीभिर्वर्षयतात्मनोः परिस्तुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देवी उवाच यत् प्रार्थते त्वया भूप त्वया च कुरनन्दना मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेयोवाच ततो वव्रे नृपो राज्यमविभ्रंशन्न जन्मनि अत्रैव च निजं राज्य हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विन्नमानसाः ममेत्यहमिति प्राज्ञ सङ्गविशुद्धिकारकां देव्योवाच स्वल्पे रहोभिः नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपुनस्य खलितं तव तत्र भविष्यति मृतस्य भूया सम्प्राप्य जन्म देवाद्विवस्वताः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्य त्वया यश्च वरोस्मत्तो विवाञ्छिताः तं प्रयच्छामि संसिद्धे तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्ता ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरथा क्षत्रियर्षभाः सूर्या जन्म समासाद्य साविर्निर्भविता मनो एवं देव्या वरं लब्ध्वा सुरथा क्षत्रियर्षभाः सूर्या जन्म समासाद्य साविर्निर्भविता मनो। क्लीं ओम जय जय मार्कण्डे पुराणे सत्यासन्तु जगदम्बार्पणमस्तु यजमानस्य कामना सिद्धिरस्तु। बोलो श्री महाकाली महालक्ष्मी महासरस्वती माता की जय। तंत्रोक्त देवी सूक्तम् ओम नमो देवे महादेवे शिवाय सततं नमः। नमः प्रकृते भद्राय नियता प्रणतास्मतां रुद्राय नमो नित्याय गौर्ये धात्रे नमो नमः। ज्योत्स्नाय चेन्द्रूपिण्ये सुखायै सततं नमः। कल्याणे प्रणतां वृद्धे सिद्धे कुर्मो नमो नमः। नैऋत्ये भूगुरतां लक्ष्मी शर्वण्ये ते नमो नमः। दुर्गाय दुर्गपारायै सारायै सर्वकारिण्ये ख्याते तथैव कृष्णायै धूम्रायै सततं नमः। अतिसौम्यातिरुद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमयेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्यविधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु
तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इंद्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु यभूतेषु सुततं तस्यै व्याप्तिदेवै नमो नमः चित्तरूपेण याकृष्टमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुता सुरैर्पूर्वमभीष्टसंश्रया तथा सुरेन्द्रदिनेषु सेविता करोतु सा न शुभहेतुरीश्वरे शुभानि भद्राण्यविहन्तु चापदः या साम्प्रतं चौद्यदैत्यतापितैरस्माभिरिषा च सुरैर्नमस्यतै या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः। बोलो श्री महाकाली महालक्ष्मी महासरस्वती देवताः माता की जय, दुर्गा माता की जय, जगदम्बा माता की जय। सप्तशती पाठाख्यस्य कर्मणः श्री दुर्गा देवी अर्पणमस्तु।